श्रीगणेशलक्ष्मीस्तोत्रम्। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नविनाशनम्। ॐ ह्रां ह्रीं ह्रं ह्रैं ह्रौं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोषी त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हिं सततं मोदकप्रियः सिन्धूरारुणवक्त्रेश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेद् भक्तिमान् नरः तस्य देहं न गेहं च स्वयं लक्ष्मीर्न मुञ्चति। श्रीगणेशलक्ष्मीस्तोत्रं सम्पूर्णम्।